नमामि शिरसा देवं गौरीपुत्रं विनायकं भक्त्याय संस्मरे नित्यम् आयुष्कामार्थसिद्धये प्रथमं वक्रतुण्डं तु ह्येकदन्तं द्वितीयकम् तृतीयं कृष्णपिङ्गं च चतुर्थं गजकर्णकम् लंबोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथाष्टमं नवमं फालचन्द्रं तु दशमं च विनायकम् एकादशं गणपतिं द्वादशं हस्तिराण्मुखम् एतद्द्वादश नामानि त्रिसन्ध्यं यः पठेन्नरः विद्यार्थी लभते विद्यां धनार्थी लभते धनम् इति श्रीगणेशद्वादशनामस्तोत्रं सम्पूर्णम्।